रुन्धते रुन्धते वावरुन्धते रुन्धत इति रुन्धते। ओम स्वस्ति। देवदेवोत्तमा देवता सार्वभौम अखिलाण्डकोटि ब्रह्माण्ड नायक भारती रमण मुख्य प्राणान्तर्यामि सीतापति श्रीरामचन्द्र स्वामिन् बहुपराक् सामवेद प्रिया सामवेद सेवाम् अवधारय। गुरुभ्यो नमः। हरिः ओम्। इदाम् मे विष्णु चक्रामादि त्रायहानि दधाति समो धामान स्यान् भोवान् ये सुले। देवदेवोत्तमा देवता सार्वभौम अखिलाण्डकोटि ब्रह्माण्ड नायक भारते रमण प्राणान्तर्यामि सीतापति श्रीरामचन्द्र स्वामिन् बहुपराक् अथर्ववेद प्रिया अथर्ववेद सेवाम् अवधारय। देवीरभिष्टाय आवो भवन्तु भीतये क्षय्योर्विश्रामन्तु नः। ओम स्वस्ति। देवदेवोत्तमा देवता सार्वभौम अखिलाण्डकोटि ब्रह्माण्ड नायक भारती रमण मुख्य प्राणान्तर्यामि सीतापति श्रीरामचन्द्र स्वामिन् बहुपराक् सच्चास्त्र प्रिया सच्चास्त्र सेवाम् अवधारय। नारायणं निखिलपूर्णगुणैकदेहं निर्दोषमाप्यतममप्यकिलैः अस्योद्भवादिदमशेषविशेषतोऽपि वन्द्यं सदा प्रियतमं मम सन्नमामि। ऊर्ध्वं प्राणमुन्नयति अपानं प्रत्यगस्यति मध्ये वामनमासीनं विश्वे देव उपासते इति श्रुतिः श्रूयते। अत्र वामनशब्दः वर्तते। तादृश वामनशब्दवाच्यत्वं कस्य वर्तते इति प्रश्नः। वामनशब्दवाच्यत्वम् अत्र